ಶ್ರೀಮನ್ ಮಧ್ವಾಚಾರ್ಯ ಮೂಲಮಹಾಸಂಸ್ಥಾನ ಉಡುಪಿ ಪರ್ಯಾಯ ಶ್ರೀ ಪುತ್ತಿಗೆ ಮಠಾಧೀಶರಾದ ಪರಮಪೂಜ್ಯ ಡಾಕ್ಟರ್ ಶ್ರೀ ಶ್ರೀ ಸುಗುಣೇಂದ್ರ ತೀರ್ಥ ಶ್ರೀಪಾದರ ಶುಭಾಶೀರ್ವಾದಗಳೊಂದಿಗೆ ತೌಳವ ಮಾಧ್ವ ಬೆಂಗಳೂರು ಪ್ರಸ್ತುತಪಡಿಸುವ ಶ್ರೀ ಪಲಿಮಾರು ಮಠದ ಇಪ್ಪತ್ತ ನಾಲ್ಕನೇ ಪೀಠಾಧಿಪತಿಗಳಾದ ಪರಮಪೂಜ್ಯ ಶ್ರೀ ಶ್ರೀ ಶ್ರೀಗಳು ರಚಿಸಿದ ಶ್ರೀ ಮಧ್ವಾಷ್ಟೋತ್ತರ ಶತನಾಮಾವಲಿ श्रीवासुदेवाय नमः श्रीमहातेजसे नमः श्रीमध्यगेहार्यनन्दनाय नमः श्रीगोदातृमोक्षदात्रे नमः श्रीरौप्यपीठेशदेवकाय नमः श्रीभूतमान्याय नमः श्रीसहजाकुलित्थकुलतर्पिताय नमः श्रीगोपुच्छलम्बनाय नमः श्रीश्रीमते नमः श्रीबालनीलाविलासवते नमः श्रीवृषक्रयिणे नमः श्रीजीर्णचेलाय नमः श्रीप्रणोदिने नमः श्रीलोकसुन्दराय नमः श्रीरमालाय नमः श्रीसर्वज्ञाय नमः श्रीतातविस्मयकारकाय नमः श्रीशिवजेत्रे नमः श्रीदुर्गमार्थवक्त्रे नमः श्रीभुजगदर्पघ्ने नमः श्रीस्वसखस्य शिरशूलनाशनाय नमः श्रीभवरोगघ्ने नमः श्रीस्वोपाध्यायज्ञानदात्रे नमः श्रीव्यासशिष्याय नमः श्रीयतीश्वराय नमः श्री अच्युतप्रेक्षवरदाय नमः श्रीमहातीर्थजगद्गुरवे नमः श्री आनन्दतीर्थाय नमः श्रीमध्वाय नमः श्रीतत्त्वज्ञाय नमः श्रीवैष्णवाग्रण्यै नमः श्रीसर्वदुर्वालिदन्तीन्द्रमृगेन्द्राय नमः श्रीजयपत्रवते नमः श्रीवादिसिंहविजेत्रे नमः श्रीबुद्धिसागरदर्पघ्ने नमः श्रीविश्वादिविष्णुनामार्थशतप्रवचनप्रभवे नमः श्रीवेदवेदाङ्गतत्त्वज्ञाय वे नमः श्रीसर्वविद्वच्छिखामणये नमः श्रीद्वात्रिंशल्लक्षणोपेताय नमः श्रीविभूषाय नमः श्रीविश्वभूषणाय नमः श्रीवेदव्यासमताम्बोधिपूर्णचन्द्राय नमः श्रीगुणार्णवाय नमः श्रीपूर्णप्रज्ञाय नमः श्रीज्ञानदात्रे नमः श्रीमानलक्षणकारकाय नमः श्रीतत्त्वसङ्ख्यानकर्त्रे नमः श्रीश्रीमत्तत्त्वविवेककृते नमः श्रीखण्डन त्रयकर्त्रे नमः श्रीतत्त्वोद्योतकारकाय नमः श्रीतत्त्वनिर्णयकर्त्रे नमः श्रीकर्मनिर्णयकारकाय नमः श्रीकथालक्षणकर्त्रे नमः श्रीगीताभाष्यकारकाय नमः श्रीगीतात्पर्यकर्त्रे नमः श्रीश्रीमदृग्भाष्यकर्त्रे नमः श्रीश्रीसूत्रभाष्यकर्त्रे नमः श्री अनुवेदान्तकारकाय नमः श्री अनुव्याख्यानकर्त्रे नमः श्रीध्वस्तसर्वदुरागमाय नमः श्रीसन्न्यायविवृतिग्रन्थकर्त्रे श्री नमः श्रीत्रैलोक्यविश्रुताय नमः श्रीतन्त्रसारकर्त्रे नमः श्रीद्वादशस्तोत्रकारकाय नमः श्रीश्रीमत्प्रणवकल्पाख्यग्रन्थकर्त्रे नमः श्रीदयानिधये नमः श्रीजयन्तीकल्पकर्त्रे नमः श्रीनखस्तवनकारकाय नमः श्रीगोप्यभारतसङ्क्षेपकर्त्रे नमः श्रीकविकुलाग्रण्यै नमः श्रीस्वभक्तकरुणाचीर्णकृष्णामृतमहार्णवाय नमः श्रीसदाचारस्मृतिग्रन्थकर्त्रे नमः श्रीपवनन्दनाय नमः श्री तात्पर्यनिर्णयग्रन्थकारकाय नमः श्री ईशावास्याद्युपनिषद्भाष्यकर्त्रे नमः श्रीजितेन्द्रियाय नमः श्रीशताधिकग्रन्थकर्त्रे नमः श्रीशरण्यत्राणतत्पराय नमः श्रीबालकृष्णप्रतिष्ठात्रे नमः श्रीबालकर्मन्द्यभीष्पदाय नमः श्रीगङ्गातारिणे नमः श्रीचित्रकर्मणे नमः श्रीम्लेच्छराजेन्द्रपूजिताय नमः श्रीजयसिंहसमाराध्याय नमः श्रीशङ्करार्यवरप्रदाय नमः श्रीत्रिविक्रमार्यविजयिने नमः श्रीत्रिविक्रमसुपूजिताय नमः श्रीत्रिविक्रमाभीष्टदात्रे नमः श्रीहृषिकेशार्यसेविताय नमः श्रीनृसिंहतीर्थवरदाय नमः श्रीजनार्दनवरप्रदाय नमः श्री उपेन्द्रतीर्थवरदाय नमः श्रीवामनार्यवरप्रदाय नमः श्रीविष्णुतीर्थवरदाय नमः श्रीरामतीर्थवरप्रदाय नमः श्री श्रीअोक्षचार्यवरदाय नमः श्रीपद्मनाभार्यसेविताय नमः श्रीनारायणार्यवरदाय नमः श्रीनृसिंहार्यवरदाय नमः श्री अक्षोभ्यतीर्थवरदाय नमः श्रीमाधवार्यवरप्रदाय नमः श्रीजयतीर्थर्यवरदाय नमः श्रीव्यासपादाम्बुजाश्रयाय नमः श्रीरामचन्द्रप्रियाय नमः श्रीसाधुभक्तमोक्षवरप्रदाय नमः श्रीषट्सहस्राधिकत्रिंशत्सहस्राब्दसुजीविताय नमः श्रीश्रीमद्भदरिकावासाय नमः श्रीपूर्णानन्दविनिर्भराय नमः श्रीकृष्णार्पण